शंभजे रामेणा विरतानि साचरचमो रामाय तस्मै नमः रामान्नास्तिपरायणं परतरं रामस्य दासोऽस्म्यहं रामे विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। बागेश्वर धाम सरकार की। हरिः ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवाग्गुंसस्तनूभिर्व्यसेमहि शतमिन्नो शरदो अन्धिदेवा जतरानश्च देवा आदिदेः पञ्चजना आदितिर्जातमदितिर्जनितवं द्यौः शान्तिरान्तरिक्षको शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वको शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। जय हो। महाराष्ट्र के साथ स्वागत में सुंदर एक संन्यास सूक्त का पाठ कृष्ण यजुर्वेद के पाठकों के द्वारा होगा। ओम